ॐ श्री गणेशाय नमः। श्री शिवरक्षास्तोत्रं विनियोगः। अस्य श्री शिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिवप्रीत्यर्थं शिवरक्षास्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्वविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करो पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्थिनी पातु दीनार्ता शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां तथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्री शिवमङ्गलाष्टकम्। भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम्। वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम्। भस्मोद्धुलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम्। सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम्। मृत्युञ्जयाय साम्बाय सृष्टिस्त्यन्तकारिणे त्र्यम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलम्। गंगाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलम्। सद्योजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम्। सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम्। मङ्गलाष्टकमेतद्वै शम्भोर्यः कीर्तयोर्दिने तस्य मृत्युभयं नास्ति रोगपीडाभयं तथा। श्रीशिवार्पणमस्तु। अथ श्री शिवगौरीस्तोत्रम्। श्रीनिपाशपुष्पसरपुण्ड्रचापकै करपङ्कजैकलितभक्तवाञ्छिताम्
तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणै उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्धवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नाम् अधिरुह्य जपारुणं तुरंगं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपाक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरं भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं
समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नैनीमदनध्वंसी कर्णो सर्वविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्थिनी पातु दीनार्ता शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात्। ग्रहभूतपिशाचाद्यैः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ति शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां तथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशिवमङ्गलाष्टकम्। भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम्। वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम्। भस्मोद्धुलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम्। सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम्। मृत्युञ्जयाय साम्बाय सृष्टिस्त्यन्तकारिणे त्र्यम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलम्। गंगाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलम्। सद्योजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम्। सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम्। मङ्गलाष्टकमेतद्वै शम्भोर्यः कीर्तयोर्दिने तस्य मृत्युभयं नास्ति रोगपीडाभयं तथा। श्रीशिवार्पणमस्तु। अथ श्री शिवगौरीस्तोत्रम्। श्रीनिपाशपुष्पसरपुण्ड्रचापकै करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम्। ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणै
उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्धवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरंगं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्यमुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम्। दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरं। भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं। ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम्। एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं
शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नैनीमदनध्वंसी कर्णो सर्वविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्थिनी पातु दीनार्ता शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ति शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां तथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशिवमङ्गलाष्टकम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धुलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्त्यन्तकारिणे त्र्यम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलम् गंगाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलम् सद्योजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम् सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम् मङ्गलाष्टकमेतद्वै शम्भोर्यः कीर्तयोर्दिने तस्य मृत्युभयं नास्ति रोगपीडाभयं तथा श्रीशिवार्पणमस्तु। अथ श्री शिवगौरीस्तोत्रम् श्रीनिपाशपुष्पसरपुण्ड्रचापकै करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्धवयसं
गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नाम् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्यमुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरं भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नैनीमदनध्वंसी कर्णो सर्वविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः
जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्थिनी पातु दीनार्ता शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यैः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ति शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां तथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशिवमङ्गलाष्टकम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धुलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्त्यन्तकारिणे त्र्यम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलम् गंगाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलम् सद्योजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम् सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम् मङ्गलाष्टकमेतद्वै शम्भोर्यः कीर्तयोर्दिने तस्य मृत्युभयं नास्ति रोगपीडाभयं तथा श्रीशिवार्पणमस्तु। अथ श्री शिवगौरीस्तोत्रम् श्रीनिपाशपुष्पसरपुण्ड्रचापकै करपङ्कजैकलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरं लीलासमुद्रां भजे
चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्यमुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशबराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरं भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्वविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः
नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यैः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ति शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां तथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशिवमङ्गलाष्टकम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धुलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्त्यन्तकारिणे त्र्यम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलम् गंगाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलम् सद्योजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम् सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम् मङ्गलाष्टकमेतद्वै शम्भोर्यः कीर्तयोर्दिने तस्य मृत्युभयं नास्ति रोगपीडाभयं तथा श्रीशिवार्पणमस्तु। अथ श्री शिवगौरीस्तोत्रम् श्रीनिपाशपुष्पसरपुण्ड्रचापकै करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्धवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं
वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वम् सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपाक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशबराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनम् कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरं भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्वविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकण्ठः पातु मे कंठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटी व्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्ता शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता
गुल्फो पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यैः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ति शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां तथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशिवमङ्गलाष्टकम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धुलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्त्यन्तकारिणे त्र्यम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलम् गंगाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलम् सद्योजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम् सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम् मङ्गलाष्टकमेतद्वै शम्भोर्यः कीर्तयोर्दिने तस्य मृत्युभयं नास्ति रोगपीडाभयं तथा श्रीशिवार्पणमस्तु। अथ श्री शिवगौरीस्तोत्रम् श्रीनिपाशपुष्पसरपुण्ड्रचापकै करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणे उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्धवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवित्रपाशहस्ता
परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्दञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिम् श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवीन्द्रचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोऽन्तसंबालारुणसमुद्युतिं पाशाङ्कुशबराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनम् कुचे कलितवल्लकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपावटाभिरामं करे जटानिविण्डितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरं भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्वा साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्।